इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः नरेन्द्रदत्त सेमवालः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य आन्ध्रप्रदेशस्य श्री सत्यसाई मण्डले पलासमुद्रम इत्यत्र NACIN इति राष्ट्रिय सीमाशुल्क अप्रत्यक्ष कर नार्कोटिक्स अकादम्याः मुख्य परिसरस्य उद्घाटनं विहितम्। सर्वकारः इक्षुरसस्य निर्याते 50% परिमितस्य निर्यातशुल्कं प्रकल्पितवान्। मन्त्रालयेन परिशोधितं खाद्यतैलम् अधिकृत्य आयातशुल्के अपचित्याः वर्तमान प्रतिशतम् अपि अस्य वर्षस्य मार्च मासं यावत् यथारूपं संस्थापितम् अस्ति। भारतीय मूलस्य अमेरिकायाः उद्यमी विवेक रामास्वामी अमेरिकायाः राष्ट्रपति निर्वाचन प्रक्रियायाः बहिर्भूतः। सः डोनाल्ड ट्रम्प इत्यस्मै समर्थनं प्रदातुं घोषणां कृतवान्। अपि च रांची नगरे अद्य महिलानां ओलम्पिक हॉकी क्वालिफायर इति निर्णायक द्वन्द्वे भारत इटली दले सम्मुखीकरिष्यतः। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य आन्ध्रप्रदेशस्य श्री सत्यसाई मण्डले पलासमुद्रम इत्यत्र NACIN इति राष्ट्रिय सीमा शुल्क अप्रत्यक्ष कर नार्कोटिक्स अकादम्याः मुख्य परिसरस्य उद्घाटनं विहितम्। राष्ट्रीय सीमा शुल्क अप्रत्यक्ष कर नार्कोटिक्स अकादमी एकं प्रमुखं प्रशिक्षण संस्थानं वर्तते, यत् भारतीय राजस्व सेवायाः अन्य संबद्ध सेवायाः च अधिकारिणां प्रशिक्षण क्षमता निर्माणे महत्वपूर्ण भूमिकां निर्वहति। अकादमी एषा सीमा शुल्क अप्रत्यक्ष कर मादक पदार्थ चेत्यादिभिः संबद्धानां नीतीनां दिशानिर्देशानां च विकासाय कार्यं करोति। अयं सकलोर्जा आवश्यकतानां पूर्तये पूर्णरूपेण सौरोर्जया सञ्चालितः परिसरत्वेन स्थास्यति। सर्वकारः इक्षुरसस्य निर्याते 50% परिमितस्य निर्यातशुल्कं प्रकल्पितवान्। अवधेयं यत् इक्षुरसः इक्षुणः उपपादत्वेन ज्ञायेत, यस्योपयोगः एल्कोहल इत्यस्य उत्पादने क्रियते। केन्द्रीय वित्त मन्त्रालयेन अस्योपरि निर्यात शुल्कः प्रकल्पितः अस्ति, यस्मिन् सन्दर्भे अधिसूचना प्रकाशिता जाता। अधिसूचनेयं गुरुवासरात् प्रभावम् आनेष्यति। एतादृशानां सामग्रीणाम् आपूर्तिः नियमितं कर्तुम् एतादृशं रणनीतिक पदक्षेपं स्वीकृतम् अस्ति। मन्त्रालयेन परिशोधितं खाद्यतैलम् अधिकृत्य आयात शुल्के अपचित्याः वर्तमान प्रतिशतम् अपि अस्य वर्षस्य मार्च मासं यावत् यथारूपं संस्थापितम् अस्ति। परिशोधितयोः सोयाबीन सूरजमुखी तैलयोः आधारभूत आयात शुल्कं 17.5% इत्यस्मात् अपचित्य 12.5% इति कृतमस्ति। खाद्यतैलयोः आयात शुल्के अपचित्याः उद्देश्यम् उपभोक्तृभ्यः न्यूनतममूल्येषु खाद्यतैलानाम् उपलब्धतायाः सुनिश्चितीकरणम् अस्ति। भारतीय मूलस्य अमेरिकायाः उद्यमी विवेक रामास्वामी अमेरिकायाः राष्ट्रपति निर्वाचन प्रक्रियायाः बहिर्भूतः। सः डोनाल्ड ट्रम्प इत्यस्मै समर्थनं प्रदातुं घोषणां कृतवान्। आयोवायां रिपब्लिकन पार्टी इत्यस्य कॉकस सम्मेलने ह्यः सायं अनुत्कृष्ट प्रदर्शनानन्तरं सः इदं निर्णयं स्वीकृतवान्। मन्यते यत् एतैः सम्मेलनैः अमेरिकायाः राष्ट्रपति निर्वाचनस्य सुदीर्घ प्रक्रिया समारभ्यते, यतो हि एतेषु एव सम्मेलनेषु रिपब्लिकन डेमोक्रेट दलयोः सदस्याः स्वकीय प्रत्याशिनं चयनं कुर्वन्ति। ध्यातव्यमस्ति यत् रामास्वामी विगतवर्षस्य फरवरी मासे राष्ट्रपति निर्वाचनाय नामाङ्कनं कर्तुं घोषणां कृतवान् आसीत्। अयोवायाः सम्मेलने विजयम् अधिगत्य डोनाल्ड ट्रम्पः रिपब्लिकन दलस्य प्रत्याशित्वेन निर्वाचनद्वन्द्वे स्पष्टरूपेण अग्रे आगच्छत्। ट्रम्पः निरन्तरं त्रिवारं राष्ट्रपतिनिर्वाचने नामाङ्कनं सम्प्राप्य पुनः एकदा वर्तमान राष्ट्रपतिं जो बाइडेन इत्येतं सम्मुखीकर्तुम् इच्छति। प्रधानमन्त्री नरेन्द्र मोदी शिव श्री स्कंद प्रसादेन सुगीतं कन्नड गीतं पूजिसलेण्डे हुगलाथाण्डे इत्यस्य एकां भक्तिपूर्ण प्रस्तुतिं सार्वजनिक सन्देशपटले प्रकाशितवान्।
श्री मोदी प्रोक्तवान् यत् इदं गीतं भगवतः श्रीरामस्य भक्तिभावनां प्रकाशयति। प्रधानमन्त्री प्रोक्तवान् यत् एतादृशैः प्रयासैः देशस्य समृद्ध सांस्कृतिक सम्पदः संरक्षितुं साहाय्यं प्राप्यते। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय मन्त्रिणा स्मृति ईरानी इत्यनया हरदीप सिंह पुरी इत्यनेन च स्विट्जरलैंड देशस्य दावोस प्रान्ते विश्व आर्थिक मञ्चस्य उपवेशनावधौ महिला नेतृत्वेन सम्बद्धस्य वी लीड लाउंज इत्यस्य उद्घाटनं कृतमस्ति। अस्मिन् अवसरे श्रीमती ईरानी प्रोक्तवती यत् भारत सर्वकारेण स्वकीयैः विविध योजना माध्यमैः देशे महिला नेतृत्वस्य विकासः सुनिश्चितः कृतः अस्ति। श्री पुरी प्रोक्तवान् यत् भारतम् अधुना महिला केन्द्रित विचारात् अग्रे संसृत्य महिला नेतृत्व विकास स्वरूपं प्रति अग्रे संवर्धितम्। वैश्विक संघर्ष, जलवायु परिवर्तन, डीप फेक चेत्यादिषु विषयेषु विवर्धमानानां चिन्तानां मध्ये वार्षिकोपवेशनस्य 54तमं संस्करणं ह्यः समारब्धम्। अयोध्यायां रामललायाः प्राणप्रतिष्ठा पूजनम् अद्य यथाविधि समारब्धम्। अयं सपर्या कार्यक्रमः 21 दिनाङ्कं यावत् प्रचलिष्यति। ध्यातव्यमस्ति यत् जनवरी मासस्य 22 दिनाङ्के प्रधानमन्त्रिणः नरेन्द्रमोदिनः उपस्थितौ प्राणप्रतिष्ठा समारोहः आयोजयिष्यते। वाणिज्योद्योगमन्त्री पीयूष गोयलः प्रोक्तवान् यत् स्टार्टअप्स इत्येतैः अमृतकाले देशं विकसितराष्ट्रं विधातुं प्रवर्तमाना यात्रा परिभाषिता करिष्यते। सः नवदिल्ल्याम् उद्योग आन्तरिक व्यापार संवर्धन विभागेन आयोजिते स्टार्टअप इत्यस्य राज्य रैंकिंग पुरस्कार समारोहस्य च अवसरे सर्वेषाम् आयुवर्गाणां जनानां स्टार्टअप इत्यस्य पारिस्थितिक तन्त्रे सम्मिलितुं भवितुं शोध नवाचारयोः योगदानं प्रदातुं च आह्वानं कृतवान्। स्टार्टअप इत्यस्मिन् विषये प्रधानमन्त्रिणः नरेन्द्रमोदिनः स्वप्नम् उल्लेखयन् श्री गोयलः अकथयत् यत् नवीन युगस्य कौशलेन भविष्योन्मुखी प्रौद्योगिक्या कृत्रिम मेधया नवाचारेण च भारतस्य भविष्यस्य रूपरेखा संस्थापयिष्यते। पुरस्कारं प्राप्तवतां प्रशंसां कुर्वन् श्री गोयलः प्रोक्तवान् यत् स्टार्टअप्स सर्वकारस्य प्राथमिकतासु प्रामुख्यं भजति। स पर्यटन कृषि समेत्य विभिन्न क्षेत्रेषु नवीन विचारेषु चिन्तनम् आवश्यकतायां बलं प्रदत्तवान्। सहैव स इदमपि प्रोक्तवान् यत् राज्येषु कार्यस्य सर्वश्रेष्ठ विधीनां परस्परम् आदानप्रदानं संवर्धितव्यम्। जम्मू कश्मीरे सर्वकारीय योजनाः अधिकृत्य आजीविका रहितेभ्यः युवकेभ्यः पश्चिम पाकिस्तान प्रान्ततः समागतेभ्यः शरणार्थिभ्यः च मार्गदर्शन साहाय्य प्रदानाय सोमवासरं सांबा जनपदे विशिष्ट शिबिरं संस्थापितम् अस्ति। अस्माकं जम्मू संवाददाता संसूचितवान् यत् एतेषां शिबिराणाम् आयोजनं बाधेरी, ग्लार, धोला, रेहियान, सांबायाः चाक गुजरात, चन्नी, मानहासन, बीजापुर जनपदस्य प्रशिक्षण संस्थान, पल्ली कार्थोली, बारी जनपदस्य ब्रह्मनाया दोलियान, घगवालस्य पंचायत तपलयाल, राजपुरा, मावा, चचवाल चेत्यादीनां पंचायत क्षेत्रेषु कृतमस्ति। एतेषां शिबिराणाम् उद्देश्यं नागरिकताधिकारं विना 7 दशकतः जम्मू कश्मीरे निवासं कुर्वतः पश्चिम पाकिस्तानस्य शरणार्थी परिवारान् लघु व्यवसायाय स्व आजीविकार्जनाय च योग्यं करणीयमस्ति। झारखण्डस्य रांची नगरे अद्य महिलानाम् ओलम्पिक हॉकी क्वालिफायर इति निर्णायक द्वन्द्वे भारत इटली दले सम्मुखीकरिष्यतः। एषा द्वयोः दलयोः अन्तिम पूल इति क्रीडा स्पर्धा भविष्यति। इयं स्पर्धा भारतीय समयानुसारि सायं 7:30 क्रीडिष्यते। इति वार्ताः।